अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भारत संयुक्त राज्य अमेरिका देशयोः मिथः व्यापार सहमति रूपरेखायाम् अभिस्वीकृतिः। संयुक्त राज्य अमेरिका भारतीयोत्पादेषु वाणिज्यिककरं प्रतिशतं 18 मितं न्यूनं कुर्यात्। भारतीय निर्यातकाः विशिष्य सूक्ष्म मध्यमोद्योगाः भवेयुः अनेन लाभान्विताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अद्य प्रभृति द्विदिवसीया मलेशिया देशीया यात्रा। प्रधानमन्त्रिणा अनवर इब्राहिम इत्यनेन सह असौ कुर्यात् द्विपक्षीयां वार्तां। प्रमुखक्षेत्राणाम् अग्रणीः कार्यपालकाधिकारिणः अपि सम्मिलेत् असौ। केन्द्रीय गृहमन्त्री अमित शाहः अद्य जम्मू कश्मीर छत्तीसगढ़ राज्ययोः कुर्यात् यात्रां। जम्मू इत्यत्र विकाससम्बद्धे उपवेशने असौ कुर्यात् सहभागितां। सायं च छत्तीसगढ़ राज्ये वरिष्ठाधिकारिभिः सह कुर्यात् उपवेशनम्। पटनारक्षिबलेन सांसदः पप्पू यादवः निगडितः। 35 वर्षपुरातने प्रकरणे निर्बन्धावधेः समाप्तेः अनन्तरम् एतत् कार्याचरणं विहितं गतम्। निर्धारिते दिनाङ्के न्यायालये न उपस्थितः आसीत् पूर्णिया सांसदः। अंडर 19 क्रिकेट वर्ल्ड कप इत्येतस्यां प्रतियोगितायां विजयश्रियं समार्जयत् भारतीयं दलम्। प्रतियोगितायाम् अन्त्यचक्रे इंग्लैंड दलं 100 धावनाङ्कैः पराजित्य षष्ठं कीर्तिमानं भारतेन रचितम्। सम्प्रति T20 वर्ल्ड कप इत्येतस्य अस्ति क्रमः। अद्य तावत् भारतीयं दलं संयुक्त राज्य अमेरिका दलं सम्मुखीकुर्यात्। भारत संयुक्त राज्य अमेरिका देशयोः मिथः व्यापार सहमति रूपरेखायाम् अभिस्वीकृतिः जाता। संयुक्त राज्य अमेरिका भारतीयोत्पादेषु सम्प्रति वाणिज्यिककरं प्रतिशतं 18 मितं न्यूनं कुर्यात् इति सूचना हि सम्प्रति आप्ता अस्ति। भारतीय निर्यातकाः अथ सूक्ष्म मध्यमोद्योगाः विशिष्य अनेन लाभान्विताः भवेयुः इति विशेषः। प्रधानमंत्री नरेंद्र मोदी दिनद्वयम् अर्थात् अद्य श्वः च मलेशिया यात्रायां भवेत्। एषा हि सूचना विदेशमन्त्रालयस्य पूर्ववर्ती क्षेत्रीय सचिवेन पी कुमारन इत्यनेन प्रकाशिता। अनेन विज्ञापितं यत् प्रधानमन्त्रिणः मोदिनः एषा तृतीया मलेशिया देशस्य यात्रा भवेत्। पी कुमारन इत्यसौ विज्ञापितवान् यत् प्रधानमन्त्रिणः एषा यात्रा देशयोः मिथः द्विपक्षीयसम्बन्धेषु व्यापकरणनीतिकसहमतिवर्धनार्थं जायमाना अस्ति। आसियान इति समूहदेशैः सह सम्बन्धान् दृढीकर्तुमपि एषः अवसरः भवेत्। अवधातव्यमस्ति यत् प्रधानमन्त्रिणः मोदिनः एषा यात्रा मलेशिया देशस्य प्रधानमन्त्रिणः अनवर इब्राहिम इत्येतस्य निमन्त्रणे जायमाना अस्ति। तत्र उभावपि नेतारौ द्विपक्षीयवार्तां समाचरेयुः अथ भारत मलेशिया देशयोः व्यापकरणनीतिकसहभागितायाः अन्तर्गतं विहितायाः प्रगतेः समीक्षणमपि कुर्युः। उत्तर प्रदेशे प्रवर्तमानायाः विशेष गहन पुनरीक्षण प्रक्रियायाः अन्तर्गतं मतदातृसूच्याम् आपत्तिपञ्जीकरणाय एकमासात्मकः समयः वर्धितं गतः। एतदनु मतदातारः मार्च मासस्य 6 दिनाङ्कं यावत् मतदातृसूच्यां संशोधनम् उत नाम संयोजनं कर्तुं शक्नुवन्ति। प्रदेशस्य मुख्यः निर्वाचनाधिकारी नवदीप ऋणवाः कथितवान् यत् साम्प्रतं यावत् प्रभूतसंख्यायां सम्प्राप्तानि फॉर्म 6 इत्येतानि आवेदनपत्राणि अथ आपत्तिपरां प्रतिक्रियां दृष्ट्वा समयसीमा संवर्धनपरः निर्णयः स्वीकृतः अस्ति। मुख्य निर्वाचनाधिकारी उक्तवान् यत् अधुना मतदातृसूच्याम् आवश्यकं संशोधनं भविष्यति। ततः परम् अन्तिमा सर्वथा परिष्कृता च मतदातृसूची एप्रिल मासस्य 10 दिनाङ्के प्रकाशिता भविष्यति। केन्द्रीय रक्षामंत्री राजनाथ सिंह उत्तराखंड राज्यस्य हरिद्वार स्थले
पूज्यस्य स्वामिनः सत्यमित्रानन्दगिरिवर्यस्य विग्रहप्राणप्रतिष्ठायाम् अथ मूर्तिस्थापनासमारोहे सम्मिलितः अभवत्। असौ स्वीये सम्बोधनक्रमे उक्तवान्, राष्ट्रस्य सुरक्षायाः अर्थः केवलं तस्य भौगोलिकसीमायाः एव संरक्षणं न भवति। वस्तुतः राष्ट्रस्य सांस्कृतिकास्मितायाः रक्षणं, राष्ट्रस्य सभ्यतान्तरवर्तिन्याः चेतनायाः सुरक्षा अपि महत्त्वपूर्णा भवति। एतस्मिन् सन्दर्भे अस्माकं सत्पुरुषाः शताब्दीभ्यः भारतस्य सांस्कृतिकधारायाः संरक्षकाः सन्ति इति। कि राष्ट्र की सुरक्षा का अर्थ केवल उसकी भौगोलिक सीमाओं की रक्षा तक ही सीमित नहीं है। एक राष्ट्र की सांस्कृतिक अस्मिता की रक्षा, एक राष्ट्र की सभ्यतागत चेतना की सुरक्षा भी मैं मानता हूं उतनी ही महत्वपूर्ण है जितनी कि देश की सीमाओं की सुरक्षा महत्वपूर्ण है। एक राष्ट्र, मैं मानता हूं, तब तक वह सुरक्षित नहीं कहा जा सकता जब तक उसकी सांस्कृतिक नींव, उसके मूल्य और उसकी पहचान सुरक्षित नहीं है। आप सभी संत और आचार्य इस पुनर्जागरण के, मैं मानता हूं, केंद्र हैं। आप सदियों से इस देश की सांस्कृतिक धारा के संरक्षक रहे हैं। तत्रैव रक्षामंत्री राजनाथ सिंहः इतोपि कथितवान् यत् भारतस्य सत्पुरुषपरम्परायाः अवबोधः विविधशब्देषु अभिव्यक्तम् एकमेव सत्यमस्ति। अस्माकं सत्पुरुषाणां परम्परा शताब्दीभ्यः अस्माकं राष्ट्रस्य बृहत्तमा शक्तिः अवर्तत इति। भारत की संत परंपरा को अगर एक वाक्य में समझना हो तो मैं समझता हूं कहा जा सकता है कि अलग अलग शब्दों में बोला गया एक ही सत्य है। समय बदला, समाज बदला, भाषा बदली, लेकिन उसका तत्व एक ही रहा है। भारत की संत परंपरा हमें स्थिरता देती है। यह हमें याद दिलाती है कि हमारी जड़ें कितनी गहरी हैं और हमारा आकाश यह कितना व्यापक है। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या ओडिशा यात्रावधौ मयूरभंज जनपदस्य सिमलिपा यशीपुर जनजाति निवासिभिः समं संवादं कृतवती, यत्र महिलानाम् अथ यूनाम् आजीविका विषयं समेत्य शिक्षा कौशल्यविकास योजनाः चर्चितं गताः। एतस्मिन् अवसरे राष्ट्रपति पदासीनया कथितं यत् नूतनः वंशक्रमः अध्ययनेन समं कौशल्यविकास पर्यावरण संरक्षणादीनां विषयाणाम् अपि महत्त्वं जानाति। असौ उक्तवती यत् अरण्यानि अस्माकं मित्राणि सन्ति। साम्प्रतं संसारः सिमिलिपालस्थलस्य जैव विविधताम् अवलोकयति इति। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या ओडिशा राज्यस्य राजधान्यां भुवनेश्वरे आयोजितं ब्लैक स्वान समिट इंडिया इत्याख्यं सम्मेलनं संबोधितवती। एतस्य शिखर सम्मेलनस्य आयोजनम् ओडिशा प्रशासनेन ग्लोबल फाइनेंस एंड टेक्नोलॉजी नेटवर्क इत्येतस्य सहयोगेन समाचरितं गतम्। स्वीय संबोधने राष्ट्रपतिवर्या कथितवती यत् भारतस्य फिनटेक इकोसिस्टम इत्येतस्य वैश्विकस्तरे प्रशंसनं जायमानमस्ति। राष्ट्रपतिवर्यया इतोपि कथितं यत् प्रविधिः सामाजिकन्यायस्य सशक्तः माध्यमरूपः भवेत्। एतदर्थं भारते प्रयासाः समाचर्यमाणाः सन्ति। विदेशमंत्री डॉ एस जयशंकरः स्वीयायाः संयुक्तराज्यामेरिकादेशस्य यात्रायाः अनन्तरं सामाजिके सञ्जालपटले एक्स इत्यत्र निजयात्रायाः प्रमुखान् अंशान् दृश्यांकनमाध्यमेन प्रकाशितवान्। विदेशमंत्री कथितवान् यत् संयुक्तराज्यामेरिकादेशस्य यात्रावधौ तत्रत्यं विदेशमन्त्रिणं मार्को रूबियो इत्येतं मिलितवान्। मेलनावधौ आवाभ्याम् ऐतिहासिकेषु भारत संयुक्तराज्यामेरिका व्यापार संधि विषयादिषु अनेकेषु महत्वपूर्णेषु द्विपक्षीय प्रकरणेषु व्यापक चर्चा समाचरिता इति। जम्मू काश्मीर यात्राक्रमे केंद्रीय गृह सहकारिता मंत्री अमित शाह भारत पाकिस्तान सीम्नि स्थितस्य गुरनाम बॉर्डर आउटपोस्ट इत्येतस्य स्थलस्य निरीक्षणं कृतवान्। अमित शाह सामाजिके सञ्जालपटले एक्स इत्यत्र छायाचित्राणि प्रकाशयन् सैनिकानां समर्पणं प्रशंसितवान्। असौ लिखितवान्, कठिनानि भौगोलिकसमाह्वानानि सन्ति, पुनरपि सैनिकाः समर्पणभावेन सीमसुरक्षां कुर्वन्तः सन्ति। एतद्दृष्ट्वा प्रत्येकमपि युवा राष्ट्रं प्रति कर्तव्यभावं, सेवाभावं, प्रेरणां च प्राप्नोति। सैनिकैः समं संवादं समाचर्य मनः
गर्वान्वितं जातम् इति। पटनारक्षिभिः गतरात्रौ पूर्णियासांसदः पप्पू यादवः निगडितः। एतत् निगडनं 35 वर्षेभ्यः पूर्वस्य एकस्मिन् प्रकरणे निर्बन्धावधेः समाप्तेः अनन्तरं सञ्जातम्। एतत् हि प्रकरणं गर्दनीबाग आरक्षिक्षेत्रेण सम्बद्धमस्ति। आरक्षिमतेन न्यायालये प्रवर्तमानस्य वादस्य श्रवणं प्रचलति स्म, किन्तु असौ निर्धारितदिनाङ्के तत्र उपस्थितः न अभवत् इत्यतः सांसदः निगडितः। तत्रैव सांसदस्य पप्पू यादवस्य आरोपः अस्ति यत् तस्मै कापि पूर्वसूचना न आसीत् इति। भारतीयदलेन अंडर-19 क्रिकेट वर्ल्ड कप इत्याख्या प्रतियोगिता विजिता। प्रतियोगितायाः निर्णायकस्पर्धायां भारतेन इंग्लैंड दलं 100 धावनाङ्कैः पराभूतम्। इयं निर्णायिका स्पर्धा हरारे स्पोर्ट्स क्लब इत्यत्र क्रीडितं गता। तत्र भारतेन आदौ पणं विजित्य निर्धारितेषु 50 कन्दुकचक्रेषु 9 स्तोभहानिपुरस्सरं 11,400 धावनाङ्काः समर्जिताः। अधुना पर्यन्तम् आसु सञ्जातप्रतियोगितासु एतल्लक्ष्यं बृहत्तमं लक्ष्यं सिद्धम्। भारतदलाय वैभव सूर्यवंशी 80 कन्दुकेषु 75 धावनाङ्कान् समर्जयन् भव्यं प्रदर्शनं कृतवान्। अस्य निर्णायकस्पर्धायां सर्वोच्चं नैजं लक्ष्यं च सिद्धं गतम्। अद्य प्रभृति T20 वर्ल्ड कप इत्याख्यायाः प्रतियोगितायाः आरम्भः जायेत। भारतीयं दलं तावत् अद्य मुम्बईस्थिते वानखेडे प्राङ्गणे क्रीडां कुर्यात्। इयं हि स्पर्धा अमेरिका दलेन समं भवेत् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।